श्री गणेशाय नमः। श्री शिव ध्यान मंत्रः। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। ईशानौ गिरिशो मृडः पशुपति शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्। श्री गणेशाय नमः। श्री शिव ध्यान मंत्रः।
ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम् ईशानौ गिरिशो मृडः पशुपते शूली शिवशङ्करौ भूतैः सह प्रथमाधिपः स्मरहरौ मृत्युञ्जयो धुर्जटी श्रीकण्ठो वृषभध्वजो हरभवौ गङ्गाधरस्त्रम्बकः श्रीरुद्रः सुरबन्धबन्धितपदः कुर्वन्तु सदा मङ्गलम्